ये तीर्थानि प्रतिदन्त सर्काबन्तो निशङ्किणः तेषाकं सहस्रयोजने पतन्वानि तन्मसि हस्ताभ्यां नमः सद्यो सद्यो जाताय भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनेभ्यां नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों कनिष्ठिकाभ्यां नमः नमो वक्रिकेभ्यो देवानां हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यः